आचार्य उमास्वामी द्वारा विरचित तत्वार्थ सूत्र। मोक्षमार्गस्य नेतारं भेत्तारं कर्मभूभृतां ज्ञातारं विश्वतत्त्वानां वन्दे तद्गुणलब्धये। त्रैकाल्यं द्रव्यषट्कं नवपदसहितं जीवषट्कायलेशाः पञ्चान्ये चास्तिकाया व्रतसमितिगतिज्ञानचारित्रभेदाः इत्येतन्मोक्षमूलं त्रिभुवनमहितैः प्रोक्तमर्हद्भिरीशैः प्रत्येति श्रद्दधाति स्पृशति च मतिमान् यः स वै शुद्धदृष्टिः। सिद्धे जयप्रसिद्धे च विहाराहणाफलं पत्ते वन्दितार्हन्ते वोच्छमाराहणाकमसो। उज्झोवणमुज्झवणं निवाहणं साहणं च निच्छरणं दंसननाणचरितं तवाणमाराहणाभनिया। प्रथम अध्याय। सम्यग् दर्शन ज्ञान चारित्राणि मोक्षमार्गः तत्त्वार्थश्रद्धानं सम्यग् दर्शनं तन्निसर्गादधिगमाद्वा जीवा जीवास्रवबन्धसंवरनिर्जरा मोक्षास्तत्त्वं नामस्थापनाद्रव्यभावतस्तन्यासः प्रमाणनयैरधिगमः निर्देशस्वामित्वसाधनाधिकरणस्थितिविधानतः सत्सङ्ख्याक्षेत्रस्पर्शन कालान्तरभावाल्पबहुत्वैश्च मतिश्रुतावधिमनःपर्ययकेवलानि ज्ञानं तत्प्रमाणे आद्ये परोक्षं प्रत्यक्षमन्यत् मतिः स्मृतिः संज्ञा चिन्ताभिनिबोध इत्यनर्थान्तरं तदिन्द्रियाणीन्द्रियनिमित्तम् अवग्रहे हावाय धारणाः बहुबहुविधक्षिप्रानिःसृतानुक्तध्रुवाणां सेतराणाम् अर्थस्य व्यञ्जनस्यावग्रहः न चक्षुरनीन्द्रियाभ्यां श्रुतं मतिपूर्वं द्व्यनेकद्वादशभेदं भवप्रत्ययोऽवधिर्देवनारकाणां क्षयोपशमनिमित्तषड्विकल्पशेषाणां ऋजुविपुलमतिमनःपर्ययः विशुद्धप्रतिपाताभ्यां तद्विशेषः विशुद्धिक्षेत्रस्वामिविषयेभ्योऽवधिमनःपर्ययोः मतिश्रुतयोर्निबन्धो द्रव्येष्वसर्वपर्यायेषु रूपिष्ववदेहे तदनन्तभागे मनःपर्ययस्य सर्वद्रव्यपर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदेकस्मिन्ना चतुर्भ्यः मतिश्रुतावदयो विपर्ययश्च सदसतोरविशेषाद्यदृच्छोपलब्धेरुन्मत्तवत् नैगमसङ्ग्रहव्यवहारर्जुसूत्रशब्दसमभिरूढैवं भूतानयाः इति तत्त्वार्थाधिगमे मोक्षशास्त्रे प्रथमोऽध्यायः। द्वितीय अध्याय। औपशमिकक्षायिकौ भावौ मिश्रश्च जीवस्य स्वतत्त्वमौदैकपारिणामिकौ च द्विनवाष्टादशैकविंशतित्रिभेदा यथाक्रमं। सम्यक्त्वचारित्रे ज्ञानदर्शनदानलाभभोगोपभोगवीर्याणि च ज्ञानाज्ञानदर्शनलब्धयश्चतुस्त्रित्रिपञ्चभेदाः सम्यक्त्वचारित्रसंयमासंयमाश्च गतिकषायलिङ्गमिथ्यादर्शना संयता सिद्धलेश्च चतुश्चतुस्त्रैकैकैकषड्भेदाः जीवभव्याभव्यत्वानि च उपयोगो लक्षणं सद्विविधोष्टचतुर्भेदः संसारिणो मुक्ताश्च समनस्कामनस्काः संसारिणस्त्रसस्थावराः पृथिव्यप्तेजो वायुवनस्पतयः स्थावराः द्वीन्द्रियादयस्त्रसाः पञ्चेन्द्रियाणि द्विविधानि निर्वृत्त्युपकरणे द्रव्येन्द्रियं लब्धुपयोगौ भावेन्द्रियं स्पर्शनरसनघ्राणचक्षुः श्रोत्राणि स्पर्शरसगन्धवर्णशब्दास्तदर्थाः श्रुतमणीन्द्रियस्य वनस्पत्यन्तानामेकं कृमिपिपीलिका भ्रमरमनुष्यादीनामेकैकवृद्धानि संज्ञिनः समनस्काः विग्रहगतौ कर्मयोगः अनुश्रेणिगतिः अविग्रहा जीवस्य विग्रहवती च संसारिणप्राक्चतुर्भ्यः एकसमया विग्रहा एकं द्वौ त्रिण्वाणाहारकः सम्मूर्छनगर्भोपपादा जन्म सचित्तशीतसंवृता सेतरा मिश्राश्चैकशस्तद्योणयः जरायुजाण्डजपोतानां गर्भः देवनारकाणामुपपादः शेषाणां सम्मूर्छनम् औदारिकवैक्रियिकाहारकतेजसकार्मणानि शरीराणि परं परं सूक्ष्मं प्रदेशतो संख्येयगुणं प्राक्तेजसात् अनन्तगुणे परे अप्रतिघाते अनादिसम्बन्धे च सर्वस्य तदादीनि भाज्यानि युगपदेकस्मिन्ना चतुर्भ्यः निरुपभोगमन्त्यं गर्भसम्मूर्छनजमाद्यम् औपपादिकं वैक्रियिकं लब्धिप्रत्ययञ्च तेजसमपि शुभं विशुद्धमव्याघाति चाहारकं प्रमत्तसंयतस्यैव नारकसम्मूर्छिनो न पुंसकानि न देवाः शेषास्त्रिवेदाः औपपादिकचरमोत्तमदेहा संख्येयवर्षायुषो नपवर्त्यायुषः इति तत्त्वार्थाधिगमे मोक्षशास्त्रे द्वितीयोऽध्यायः। तृतीय अध्याय। रत्नशर्करा वालुका पङ्कधूमतमो महातमप्रभा भूमयो घनाम्बुवाताकाशप्रतिष्ठा सप्ताधोदः तासु 30 25 15 त्रिपञ्चोनैकनरकशतसहस्राणि पञ्च चैव यथाक्रमं नारका नित्या शुभतरलेशा परिणामदेहवेदना विक्रियाः परस्परोदीरितदुःखाः संक्लिष्टा सुरोदीरितदुःखाश्च प्राक्चतुर्थ्याः तेष्वेकत्रिसप्तदश सप्तदशद्वाविंशतित्रयस्त्रिंशत् सागरोपमा सत्त्वानां परास्थितिः जम्बूद्वीपलवणोदादयः शुभनामानो द्वीपसमुद्राः द्विर्द्विर्विष्कम्भा। पूर्वपूर्वपरिक्षेपिनो बलया कृतयः। तन्मध्ये मेरुणाभिर्वृत्तो योजनशतसहस्रविष्कम्भो जम्बूद्वीपः। भरतहैमवत हरिविदेहरम्यक हैरण्यवतैरावतवर्षाः क्षेत्राणि। तद्विभाजिनः पूर्वापरायता हिमवन्महाहिमवन् निषधनीलरुक्मिशिखरिणो वर्षधरपर्वताः। हेमार्जुनतपनीयवैडूर्यरजतहेममयाः। मणिविचित्रपार्श्वा उपरि मूले च तुल्यविस्ताराः। पद्ममहापद्मतिगिञ्च केसरी महापुण्डरीकपुण्डरीका रथास्तेषामुपरि। प्रथमो योजनसहस्रायामस्तदर्थविष्कम्भो रथः। दशयोजनावगाहः। तन्मध्ये योजनं पुष्करं तद्विगुणद्विगुणा रथा पुष्कराणि च। तन्निवासिन्यो देव्यः श्रीधृतिकीर्तिबुद्धिलक्ष्म्यः पल्योपमस्थितयः ससामाणिकपरिषत्काः। गङ्गा सिन्धुरोहिद्रोहितास्या हरिद्धरिकान्ता सीता सीतोदा नारी नरकान्ता सुवर्णरूप्यकूला रक्ता रक्तोदाः सरितस्तन्मध्यगाः। द्वयोर्द्वयोः पूर्वाः पूर्वगाः शेषास्त्वपरगाः। चतुर्दशनदी सहस्रपरिवृता गङ्गा सिन्ध्वादयो नद्यः। भरतः 26 पञ्चयोजनशतविस्तारः षट्चैकोनविंशतिभागायोजनस्य। तद्विगुणद्विगुणविस्तारा वर्षधरवर्षा विदेहान्ताः। उत्तरा दक्षिणतुल्याः। भरतैरावतयोर्वृद्धिह्रासौ षट्समयाभ्यामुत्सर्पिण्यवसर्पिणीभ्यां ताभ्यां परा भूमयोऽवस्थिताः। एकद्वित्रिपल्योपमस्थितयो हैमवतकहारिवर्षकदैवकुर्वकाः। तथोत्तराः विदेहेषु सङ्ख्येयकालाः। भरतस्य विष्कम्भो जम्बूद्वीपस्य 90 भागः। द्विर्धातकी खण्डे पुष्करार्धे च प्राङ्मानुषोत्तरान्मनुष्याः आर्या म्लेच्छाश्च। भरतैरावतविदेहा कर्मभूमयोऽन्यत्र देवकुरुत्तरकुरुभ्यः। दृस्थितिपरावरे त्रिपल्योपमान्तरमुहूर्ते तिर्यग्योनिजानाञ्च इति तत्त्वार्थाधिगमे मोक्षशास्त्रे तृतीयोऽध्यायः। चतुर्थ अध्याय। देवाश्चतुर्निकायाः आदितस्त्रिषु पीतान्तलेशाः दशाष्टपञ्चद्वादशविकल्पाः कल्पोपपन्नपर्यन्ताः। इन्द्रसामाणिकत्रायस्त्रिंशपारिषदात्मरक्षलोकपालानीकप्रकीर्णकाभियोग्यकिल्बिषिकाश्चैकशः। त्रायस्त्रिंशलोकपालवर्जा व्यन्तरज्योतिष्काः। पूर्वयोन्द्वीन्द्राः कायप्रविचारा ऐशानात् शेषाः स्पर्शरूपशब्दमणः प्रविचाराः। परे प्रविचाराः। भवनवासिनो सुरनागविद्युत् सुपर्णाग्निवातस्तनितो दधिद्वीपदिक्कुमाराः। व्यन्तराः किन्नरकिं पुरुषमहोरग गन्धर्वयक्षराक्षसभूतपिशाचाः। ज्योतिष्काः सूर्याचन्द्रमसौ ग्रहणक्षत्रप्रकीर्णकतारकाश्च। मेरुप्रदक्षिणा नित्यगतयो नृलोके तत्कृतकालविभागः बहिरवस्थिताः वैमानिकाः कल्पोपपन्नाः कल्पातीताश्च उपर्युपरि सौधर्मैशाणसानत्कुमार माहेन्द्र ब्रह्मोत्तर लान्तवकापिष्टशुक्रमहाशुक्रशतार सहस्रारे श्वाणत प्राणतयोरारणाच्युतयोर्णवसुग्रैवेयकेषु विजय वैजयन्त जयन्ता पराजितेषु सर्वार्थसिद्धौ च स्थितिप्रभावसुखद्युतिलेशा विशुद्धीन्द्रियावधिविषयतोऽधिकाः गतिशरीरपरिग्रहाभिमानतो हीनाः पीतपद्मशुक्ललेशाद्वित्रिशेषेषु प्राग्रैवेयकेभ्यः कल्पाः ब्रह्मलोकालयालोकान्तिकाः सारस्वतादित्यवन्यरुणगरदतोयतुषिताव्याबाधारिष्टाश्च विजयादिषु द्विचर्माः औपपादिकमनुष्येभ्यः शेषास्तिर्यज्ञोणयः स्थितिरसुरनागसुपर्णद्वीपशेषाणां सागरोपमत्रिपल्योपमार्धहीनमिता सौधर्मैशाणयोः सागरोपमे अधिके सानत्कुमारमाहेन्द्रयोः सप्त त्रिसप्तनवैकादशत्रयोदश पञ्चदशभिरधिकानि तु आरणाच्युतादूर्ध्वमेकैकेन नवसु ग्रैवेयकेषु विजयादिषु सर्वार्थसिद्धौ च अपरापल्योपममधिकं परतः परतः पूर्वा पूर्वानन्तरा नारकाणां च द्वितीयादिषु दशवर्षसहस्राणि प्रथमायां भवनेषु च व्यन्तराणां च परापल्योपममधिकं ज्योतिष्काणां च तदष्टभागोपरा लोकान्तिकानामष्टौ सागरोपमानि सर्वेषाम् इति तत्त्वार्थाधिगमे मोक्षशास्त्रे चतुर्थोऽध्यायः। पंचम अध्याय। अजीवकाया धर्माधर्माकाशपुद्गलाः द्रव्याणि जीवाश्च नित्यावस्थितान्यरूपाणि रूपिणः पुद्गलाः आकाशादेकद्रव्याणि निष्क्रियाणि च असंख्येयाः प्रदेशा धर्माधर्मैकजीवानाम् आकाशस्यानन्ताः संख्येया संख्येयाश्च पुद्गलानां नाणोः लोकाकाशे वगाहः धर्माधर्मयोः कृत्स्ने एकप्रदेशादिषु भाज्यः पुद्गलानाम् असंख्येयभागादिषु जीवानां प्रदेशसंहारविसर्पाभ्यां प्रदीपवत् गतिस्थित्युपग्रहो धर्माधर्मयोरुपकारः आकाशस्यावगाहः शरीरवाङ्मनःप्राणापानाः पुद्गलानां सुखदुःखजीवितमरणोपग्रहाश्च परस्परोपग्रहो जीवानां वर्तनापरिणामक्रियाः परत्वापरत्वे च कालस्य स्पर्शरसगन्धवर्णवन्तः पुद्गलाः शब्दबन्धसौक्ष्म्यस्थौल्यसंस्थानभेदतमश्छायातपोद्योतवन्तश्च अनवः स्कन्धाश्च भेदसङ्गातेभ्य उत्पद्यन्ते भेदादनुः भेदसङ्गाताभ्यां चाक्षुषः सद्रव्यलक्षणम्। उत्पादव्ययद्रव्ययुक्तं सत् तद्भावाव्ययं नित्यम् अर्पितानर्पितसिद्धेः स्निग्धरुक्षत्वाद्बन्धः। न जगण्यगुणानां गुणसाम्ये सदृशाणां द्व्यधिकादिगुणानां तु बन्धेऽधिकौ पारिणामिकौ च गुणपर्ययवद्द्रव्यं कालश्च सोऽनन्तसमयः द्रव्याश्रया निर्गुणा गुणाः तद्भावः परिणामः इति तत्त्वार्थाधिगमे मोक्षशास्त्रे पञ्चमोऽध्यायः। षष्ठाध्याय। कायवाङ्मनः कर्मयोगः स आस्रवः शुभपुण्यस्याशुभपापस्य सकषायाकषाययोः साम्परायिकैर्यापतयोः इन्द्रियकषायाव्रतक्रियाः 5 चतुः 5 25 संख्याः पूर्वस्य भेदाः तीव्रमन्दज्ञाताज्ञातभावाधिकरणवीर्यविशेषेभ्यस्तद्विशेषः अधिकरणं जीवाजीवाः आद्यं संरम्भसमारम्भारम्भयोगकृतकारितानुमत कषायविशेषै स्त्रीस्त्रीस्त्रीश्चतुश्चैकशः निर्वर्तनानिक्षेपसंयोगनिसर्गा द्विचतुर्द्वित्रिभेदाः परं तत्प्रदोषनिन्नवमात्सर्यान्तराया साधनोपघाता ज्ञानदर्शनावरणयोः दुःखशोकतापाक्रन्दनवधपरिदेवनान्यात्मपरोभयस्थान्य सद्वेद्यस्य भूतवृत्त्यनुकम्पादानसरागसंयमादियोगक्षान्तिः शौचमिति सद्वेद्यस्य केवलिश्रुतसङ्गधर्मदेवावर्णवादो दर्शनमोहस्य कषायोदया तीव्रपरिणामश्चारित्रमोहस्य बह्वारम्भपरिग्रहत्वं नारकस्यायुषः मायातैर्यज्ञोऽनस्य अल्पारम्भपरिग्रहत्वं मानुषस्य स्वभावमार्दवञ्च निःशीलव्रतत्वं च सर्वेषां सरागसंयमसंयमा कामनिर्जरा बालतपांसि दैवस्य सम्यक्त्वञ्च योगवक्रता विसंवादनचाशुभस्य नाम्नः तद्विपरीतं शुभस्य दर्शनविशुद्धिर्विनयसम्पन्नता शीलव्रतेष्वनतिचारो भीक्ष्णज्ञानोपयोगसंवेगौ शक्तितस्त्यागतपसि साधुसमाधिर्वैयावृत्त्यकरणमहरदाचार्य बहुश्रुतप्रवचनभक्तिरावश्यका परिहानिर्मार्गप्रभावणा प्रवचनवत्सलत्वमिति तीर्थकरत्वस्य परात्मनिन्दा प्रशंसे सदसद्गुणोच्छादनोद्भावने च नीचैर्गोत्रस्य तद्विपर्ययो नीचैर्वृत्त्यनुत्सेकौ चोत्तरस्य विघ्नकरणमन्तरायस्य इति तत्त्वार्थाधिगमे मोक्षशास्त्रे षष्ठोऽध्यायः। सप्तमाध्याय। हिंसानृतस्तेया ब्रह्मपरिग्रहेभ्यो विरतिर्व्रतं देशसर्वतोऽनुमहति तत्स्थैर्यार्थं भावनाः 5 5 वाङ्मनोगुप्तिर्या दाननिक्षेपणसमित्या लोकितपानभोजनानि 5 क्रोधलोभभीरुत्वहास्यप्रत्याख्यानान्यनुवीचिभाषणं च 5 शून्यागारविमोचिता वासपरोपरोधा करणभैक्षशुद्धिसधर्मा विसंवादाः 5 स्त्रीरागकथा श्रवणतन्मनो। हराङ्गनिरीक्षणपूर्वरतानुस्मरण वृश्येष्टरस स्वशरीरसंस्कारत्यागाः पञ्च। मनोज्ञा मनोज्ञेन्द्रियविषयरागद्वेषवर्जनानि पञ्च। हिंसादिष्विहामुत्रापायावद्यदर्शनं दुःखमेव वा। मैत्रीप्रमोदकारुण्यमाध्यस्थ्यानि च सत्त्वगुणाधिकक्लिश्यमाणा विनयेषु जगत्कायस्वभावं वा संवेगवैराग्यार्थं प्रमत्तयोगात् प्राणव्यपरोपणं हिंसा असदभिधानमनृतम् अदत्तादानं स्तेयं मैथुनमब्रह्म मूर्छा परिग्रह निःशल्यो व्रती अगार्यनगारश्च अनुव्रतो गारी। दिग्देशानर्थदण्डविरतिसामायिकप्रोषधोपवासोपभोग परिभोग परिमाणातिथि संविभागव्रतसम्पन्नश्च। मारणान्तिकीं सल्लेखणां जोषिता शङ्का काङ्क्षा विचिकित्सान्यदृष्टिप्रशंसा संस्तवाः सम्यग्दृष्टेरतिचाराः। व्रतशीलेषु पञ्च पञ्च यथाक्रमं बन्धवदच्छेदातिभारारोपणान्नपाननिरोधाः। मिथ्योपदेशरहोभ्याख्यानकूटलेखक्रिया न्यासापहारसाकारमन्त्रभेदाः। स्तेन प्रयोगतदार्हता दानविरुद्धराज्यातिक्रम हीनाधिकमानोन्मानप्रतिरूपकव्यवहाराः। परविवाहकरणे त्वरिका परिग्रहिता परिग्रहिता गमनानङ्गक्रीडा कामतीव्राभिनिवेशाः। क्षेत्रवास्तुहिरण्यसुवर्णधनधान्य दासीदासकुप्यप्रमाणातिक्रमाः। ऊर्ध्वाधस्तिर्यग्व्यतिक्रमक्षेत्रवृद्धिस्मृत्यन्तराधानानि। आनयनप्रेष्यप्रयोगशब्दरूपानुपातपुद्गलक्षेपाः। कन्दर्पकौत्कुच्यमौकर्या समीक्षाधिकरणोपभोगपरिभोगानर्थक्यानि। योगदुष्प्रणिधानानादरस्मृत्यनुपस्थानानि। अप्रत्यवेक्षिता प्रमार्जितोत्सर्गादानसंस्तरोपक्रमणा नादरस्मृत्यनुपस्थानानि। सचित्तसम्बन्धसम्मिश्राभिषवदुपक्वाहाराः। सचित्तनिक्षेपापिधानपरव्यपदेशमात्सर्यकालातिक्रमाः। जीवितमरणाशंसा मित्रानुरागसुखानुबन्धनिदानानि। अनुग्रहार्थं स्वस्यातिसर्गोदानं विधिद्रव्यदातृपात्रविशेषात् तद्विशेषः इति तत्त्वार्थाधिगमे मोक्षशास्त्रे सप्तमोऽध्यायः। अष्टमाध्याय। मिथ्यादर्शनाविरतिप्रमादकषाययोगा बन्धहेतवः। सकषायत्वा जीवकर्मणो योग्यान् पुद्गलानादत्ते स बन्धः। प्रकृतिस्थित्यनुभवप्रदेशास्तद्विधयः। आद्यो ज्ञानदर्शनावरणवेदनीयमोहनीयायुर्नाम गोत्रान्तरायाः। 95 28 44 द्विपञ्चभेदा यथाक्रमं। मतिश्रुतावधिमनः पर्ययकेवलानां चक्षुरचक्षुरवधि केवलानां निद्रा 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 प्रचला प्रचला प्रचलास्थानग्रदयश्च सदसद्वेध्ये दर्शनचारित्रमोहनीया कषाय कषाय वेदनीयाख्या स्त्री द्विनवषोडशभेदाः। सम्यक्त्वमिथ्यात्वतदुभयान्यकषाय कषायो हास्यरत्यरतिशोकभयजुगुप्सा स्त्रीपुन्नपुंसकवेदा अनन्तानुबन्ध प्रत्याख्यान संज्वलनविकल्पाश्चैकशः क्रोधमानमायालोभाः नारकतैर्यज्ञोणमानुषदैवानि गतिजातिशरीराङ्गोपाङ्गनिर्माणबन्धन संघातसंस्थानसंहनन स्पर्शरसगन्धवर्णानुपूर्व्या गुरुलघूपघातपरघाता तपोद्योतोच्छ्वासविहायोगतयः प्रत्येकशरीरत्रससुभगसुस्वर शुभसूक्ष्मपर्याप्तिस्थिरादेययशः कीर्तिसेतराणि तीर्थकरत्वं च उच्चैर्नीचैश्च दानलाभभोगोपभोगवीर्याणाम् आदितस्त्रिसृणामन्तरायस्य च त्रिंशत्सागरोपमकोटिकोट्यः परास्थितिः सप्ततिर्मोहनीयस्य विंशतिर्नामगोत्रयोः त्रयस्त्रिंशत्सागरोपमान्यायुषः अपरा द्वादशमुहूर्ता वेदनीयस्य नामगोत्रयोरष्टौ शेषाणामन्तर्मुहूर्ता विपाकोऽनुभवः स यथा नाम ततश्च निर्जरा नाम प्रत्ययाः सर्वतो योगविशेषात् सूक्ष्मैकक्षेत्रावगाहस्थिताः सर्वात्मप्रदेशेष्वनन्तानन्तप्रदेशाः सद्वेद्यशुभायुर्नाम गोत्राणि पुण्यम् अतोऽन्यत् पापम् इति तत्त्वार्थाधिगमे मोक्षशास्त्रे अष्टमोऽध्यायः। नवम अध्याय। आस्रवनिरोधः संवरः सगुप्तिसमितिधर्मानुप्रेक्षा परीशः जयचारित्रैः तपसा निर्जरा च सम्यग्योगनिग्रहो गुप्तिः ईर्याभाषैषणादाननिक्षेपोत्सर्गाः समितयः उत्तमक्षमामार्दवार्जव शौच सत्यसंयम तपस्त्यागा किञ्चन्य ब्रह्मचर्याणि धर्मः अनित्या शरण संसारे कत्वा शुच्यास्रव संवर निर्जरा लोकबोधिदुर्लभ धर्मस्वाख्या तत्त्वानुचिन्तनमनुप्रेक्षाः मार्गाचवन निर्जरार्थं परिषोढव्याः परीषहाः क्षुप्तिपासा शीतोष्णदंशमशकनाज्ञारतिस्त्री चर्या निषद्ध्या शय्या क्रोशवदयाचना लाभरोगतृणस्पर्शमलसत्कार प्रज्ञाज्ञानादर्शनानि सूक्ष्मसाम्पराय छद्मस्तवीतरागयोश्चतुर्दश एकादशजिने बादरसाम्पराये सर्वे ज्ञानावरणे प्रज्ञाज्ञाने दर्शनमोहान्तराययोर्दर्शनालाभौ चारित्रमोहे नाज्ञारतिस्त्री निषद्ध्या क्रोशयाचना सत्कार पुरस्काराः वेदनीये शेषाः एकादयो भाज्या युगपदेकस्मिन्नैकोनविंशतेः सामायिकच्छेदोपस्थापना परिहार विशुद्धि सूक्ष्मसाम्पराय यथाख्यातमिति चारित्रम् अनशनावमौदर्यवृत्तिपरिसङ्ख्यानरसपरित्यागविविक्तशय्यासन कायक्लेशाबाह्यं तपः प्रायश्चित्तविनयवैयावृत्त्यस्वाध्यायव्युत्सर्गध्यानान्युत्तरं नवचतुर्दश पञ्चत्विभेदा यथाक्रमं प्राग्ध्यानात् आलोचना प्रतिक्रमण तदुभयविवेकव्युत्सर्ग तपश्छेद परिहारोपस्थापनाः ज्ञानदर्शनचारित्रोपचाराः। आचार्योपाध्याय तपस्वी शैक्षग्लानगणकुलसङ्गसाधुमनोज्ञानां वाचनाप्रच्छनानुप्रेक्षाम्नाय धर्मोपदेशाः बाह्याभ्यन्तरोपद्योः उत्तमसंहननस्यैकाग्रचिन्तानिरोधो ध्यानमान्तरमुहूर्तात् आर्तरौद्रधर्म्यशुक्लाणि परे मोक्षहेतुः आर्तममनोज्ञस्य संप्रयोगे तद्विप्रयोगाय स्मृतिसमन्वाहारः विपरीतं मनोज्ञस्य वेदनायाश्च निदानञ्च तद्विरतदेशविरतप्रमत्तसंयतानां हिंसानृतस्तेयविषयसंरक्षणेभ्यो रौद्रमविरतदेशविरतयोः आज्ञापायविपाकसंस्थानविचयाय धर्म्यं शुक्ले चाद्ये पूर्वविदः परे केवलिनः पृथक्त्वैकत्ववितर्कसूक्ष्मक्रियाप्रतिपातिविपरतक्रियानिवर्तीनि त्रैकयोगकाययोगायोगानाम् एकाश्रये सवितर्कविचारे पूर्वे अविचारं द्वितीयं वितर्कः श्रुतं विचारोऽर्थव्यञ्जनयोगसङ्क्रान्तिः सम्यग्दृष्टिश्रावकविरतानन्तवियोजक दर्शनमोहक्षपकोपशमकोपशान्तमोहक्षपक क्षीणमोहजिनाः क्रमशो सङ्ख्येयगुणनिर्जराः पुलाकबकुशकुशलनिर्ग्रन्थस्नातका निर्ग्रन्थाः संयमश्रुतप्रतिसेवनातीर्थलिङ्गलेशोपपाद स्थानविकल्पतः साध्याः इति तत्त्वार्थाधिगमे मोक्षशास्त्रे नवमोऽध्यायः। दशमाध्याय। मोहक्षयाज्ञानदर्शनावरणान्तरायक्षयाच्च केवलं बन्धहेत्वभावनिर्जराभ्यां कृत्स्नकर्मविप्रमोक्षो मोक्षः औपशमिकादिभव्यत्वानाञ्च अन्यत्र केवलसम्यक्त्वज्ञानदर्शनसिद्धत्वेभ्यः तदनन्तरमूर्ध्वं गच्छत्यालोकान्तात् पूर्वप्रयोगादसङ्गत्वादबन्धच्छेदात् तथा गतिपरिणामाच्च आविद्धकुलालचक्रवद्व्यपगतलेपालाभुवदेरण्डबीजवदग्निशिखावच्च धर्मास्तिकायाभावात् क्षेत्रकालगतिलिङ्गतीर्थचारित्रप्रत्येकबुद्धबोधित ज्ञानावगाहनान्तर संख्याल्पबहुत्वतः साध्याः इति तत्त्वार्थाधिगमे मोक्षशास्त्रे दशमोऽध्यायः। मोक्षमार्गस्य नेतारं भेत्तारं कर्मभूभृतां ज्ञातारं विश्वतत्त्वानां वन्दे तद्गुणलब्धये। कोटिशतं द्वादश चैव कोट्यो लक्षाण्यशीतिस्त्र्यधिकानि चैव पञ्चाशदष्टौ च सहस्रसङ्ख्या मेतच्छ्रुतं पञ्चपदं नमामि। अर्हन्तभासि यत्थं गणहरदेवेहिं गन्थियं सौवं पनमामि भक्तिजुत्तो सुदनानमहो वयं शिरसा। अक्षरमात्रपदस्वरहीनं व्यञ्जनसन्धिविवर्जितरेफं साधुभिरत्र मम क्षमितव्यं को न विमुह्यति शास्त्रसमुद्रे। दशाध्याये परिच्छिन्ने तत्त्वार्थे पठिते सति। फलं स्यादुपवासस्य भाषितं मुनिपुङ्गवै। तत्त्वार्थसूत्रकर्तारं गृध्रपिच्छोपलक्षितं वन्दे गणीन्द्रसञ्जात मुमास्वामी मुनीश्वरं। जंसक्कयितं किरयि जम्पणसक्कयितहेव सद्दहणं सद्दहमाणो जीवो पावै अजरामरं ठाणं। तव यरणं वयधरणं संयमसरणं च जीवदयाकरणं अन्ते समाहि मरणं चौविह दुःखं निवारे। इति तत्त्वार्थसूत्रपरिणाम तत्त्वार्थाधिगम मोक्षशास्त्रं समाप्तम्।